चंडिकां ययो यस्य देवस्य यद्रोपम यदा भूषण वाहनं तत्वदेवहिद शक्तिरसुरान् यत्तो माययो अमसायक्ताविपालात्रे साक्ष स्तोत्रगमंडलो आयादा ब्राह्मणशक्ति ब्रह्माणेत्यविधियते माहेश्वरी वशा त्रिशूलवरधारिणी माहिवलया प्राप्ता चन्द्ररेखा विभूषणा कौमारी शक्तिहस्ता च दैत्यानम्बिका गुहरूपिणी तथैव वैष्णवी शक्तिकरणोपरिसंस्थिता शङ्खचक्रगदा शङ्खकटकहस्तान्युपाययौ यज्ञवाराहमतुलम् रूपय्या बिभ्रतो हरेः शक्तिः दत्र वाराहीम् बिभ्रतीतनम् नारसिंही नृसिंहस्य सदृशं सदृशम् वपुः प्राप्ता तत्र तटाक्षेपक्षिप्तनक्षत्रसंवहति